नमस्कारः सुप्रभातम्। अद्यतनी वार्ताः। सम्पूर्णे उत्कलप्रदेशे उत्कलदिवसस्य पालनम्। अद्य उत्कलदिवसः। प्रातः समग्रराज्ये उत्कलदिवसस्य पालनं भवति। प्रतिवर्षम् एप्रिल् मासस्य प्रथमदिनाङ्के उत्कलदिवसस्य पालनं भवति। प्राक् ओडिशाराज्यं बिहारप्रदेशेन सह मिलितः आसीत्। ओडिशायाः मधुसूदन गोपबन्धु आदीनां महापुरुषाणां प्रचेष्टया 37+19तमे वर्षे एप्रिल् मासस्य प्रथमदिनाङ्के ओडिशा स्वतन्त्रप्रदेशे गठनः अभवत्। तदा आरभ्य उत्कलदिवसस्य पालनं भवति। भुवनेश्वरे मेट्रो रेल परियोजना प्रारब्धा अस्ति। मेट्रो रेलयानं कार्यं प्रारब्धम् अस्ति। विमानस्थानकतः त्रिशूलिया मध्ये 20 रेलस्थानकानि निर्मितानि भविष्यन्ति। दिल्ला मेट्रो रेल निगमेन निर्माणकार्यं प्रारब्धम् अस्ति। प्रथमचरणस्य भुवनेश्वर विमानस्थानकात् त्रिशूलिया पर्यन्तं मेट्रो मार्गस्य निर्माणं भविष्यति। अस्य कृते 6,55,200 कोटि रूप्यकाणि व्ययितानि भविष्यन्ति। भ्रमकारयानचालनेन चायविक्रेतुः मृत्युः अभवत्। भुवनेश्वरे कार दुर्घटनायां चायविक्रेतुः मृत्युः अभवत्। मृतकस्य याजपुरस्य बिंझारपुरस्य दिलीप परिडा इति परिचयः अभवत्। शहीदनगर पुलिस थानस्य पंडा उद्यान समीपे एतादृशी दुर्घटना अभवत्, परन्तु प्रमादेन वाहनचालनस्य कारणेन एतादृशी घटना अभवत्। महती विषयः अस्ति यत् कटकमण्डलस्य एकस्य विधायकस्य वाहनेन सह सम्बन्धः अस्ति इति सूचना अस्ति। माओवादिनः मार्गे अग्नि प्रज्वलितवन्तः। छत्तीसगढस्य कुसुममण्डले केचन सशस्त्र उग्रवादिनः मार्गे यानम् अग्निप्रहारं कृतवन्तः। जनसमूहः मण्डलस्य दुलेड् मुकुराजुकु मुख्यमार्गे वाहनं स्थगयित्वा तत्र वासिनः बहिः क्षिप्त्वा यानम् अग्निना प्रज्वलितवन्तः। यानं दग्धं कृत्वा जनसमूहः प्रस्थितवान्। तस्मिन् मार्गे गच्छन्तः जनाः आतङ्किताः आसन्। न्यायालयानां कार्याणि 8 एप्रिलतः प्रातः भविष्यन्ति। राज्ये तीव्र ग्रीष्मकालं दृष्ट्वा न्यायपालिका प्रातः न्यायालयस्य कृते सूचना प्रदत्ता अस्ति। आगामि एप्रिल् मासस्य 8 दिनाङ्कात् आरभ्य राज्ये सर्वस्मिन् मण्डले न्यायालये च प्रातः काले कार्याणि भविष्यन्ति। ततः तस्मात् दिवसात् न्यायालयाः प्रातः 7 अपराह्नः 1 पर्यन्तं कार्यं करिष्यन्ति। जन्मदिनस्य अपूपं खादित्वा 10-वर्षीयाः बालिकायाः मृत्युः। जन्मदिन उत्सवे दुर्घटना अभवत्। जन्मदिनस्य अपूपं खादित्वा 10-वर्षीयाः बालिकायाः मृत्युः अभवत्। तादृशी दुर्लभा दुःखद घटना पंजाब देशे घटिता अस्ति। कन्यायाः जन्मदिनम् आयोजयितुं परिवारः अन्तर्जालद्वारा अपूपम् आदिशितवान्। पटियाला नगरस्य एकस्मात् बेकरीतः चॉकलेट केक आज्ञापितः आसीत्। परिवारेण बालिकायाः जन्मदिनम् एकम् अपूपं कर्तित्वा आचरितम्। क्रिकेट चतुरङ्गयोः महान् संयोगः। क्रीडाजगति बहवः क्रीडादम्पतयः सन्ति, परन्तु श्रीक्षेत्र पुरी नगरे लोकप्रिय क्रीडा क्रिकेट चतुरङ्गयोः एकत्र आगतौ। चतुराङ्गी अपराजिता गोचिकरस्य च क्रिकेट क्रीडकस्य लेखकस्य तथा उद्योगी सौरजित् प्रधानस्य च युगळं राज्य क्रीडाजगति दुर्लभं प्रसिद्धं च युगळम् अस्ति। अस्य क्रीडादम्पतयोः कथा अत्यन्तं विशिष्टा अस्ति। भारतस्य विकासः अस्माकं दायित्वम् अस्ति। धनवान् पुरुषः तथा रिलायन्स उद्योगस्य प्रमुख मुकेश अम्बानी अवदत् यत् व्यापारिणः देशस्य सुदृढीकरणस्य दिशि कार्यं कुर्वन्तु। प्रधानमन्त्री नरेन्द्र मोदी 47+200 वर्षपर्यन्तं देशस्य विकासाय लक्ष्यं निर्धारितवान्। अस्य लक्ष्यस्य प्राप्तौ व्यापारजगतः महत्त्वपूर्णा भूमिका अस्ति। इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।